नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् इरुपत्नाल् प्रह्लादचरितम् हिरण्याक्षे पोत्री प्रवरवभुषा देव भवता हदेशोगक्रोध ग्लभितधृतिरेतस्य सखजः हिरण्यप्रारम्भः कशिपुर मारारादिसदसि प्रदिज्ञामादेने तव किल पदार्तम् मधुरिपो विदातारम् गोरम् सकलु तपसि त्वानचिरदः पुरः कुर्वन् सुरनरमृहाध्यैरनिधनम् परम् लब्ध्वा दृक्तो जगदिह भवन्नायगमिदम् परिक्षुन्दन्निन्द्रात् अहरददिवम् त्वामगणयन् निहन्तुम् त्वाम् भूयः तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्दर् ददिदहृदये सूक्ष्मवभुषा न दनुैस्तत्राभि अखिलभुवनान्दे च मृगयन् वियायादम् मत्वा सकलु चिदकाशीन्ववृदे ततोऽस्य प्रह्लादः समजनिसुदो गर्भवसतौ मुनेर्वीणापाणेः अधिगदभवद्भक्तिमहिमा स वैजात्यादैत्यः शिशुरभि समेत्य त्वैरदिम् गतस्त्वद्भक्तानाम् वरद परमोदाहरणनाम् सुरारीणाम् हास्यम् तव चरणदास्यम् सुदे स दृष्ट्वा दुष्टात्मा गुरुविरशिषि चिरममुम् गुरु चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वम् तव ववृदे अतीतेषु श्रेष्ठम् किमिति परिपृष्टे दतनये भवल् भक्तिम् वर्याम् अभिगदति पर्याकुलदृधिः गुरुभ्यो रोषित्वा स गजमदिरस्येत्यभिविदन् वधोपायानस्मिन् व्यदनुदभवत्पादशरणे सुबगुमदिदो निर्घजहणैः महासर्पैर्दष्टोऽपि अनशनहराहारविदुदः गिरीन्द्रावक्षित्तोऽपि अहः परमात्मन्नयि वि भो त्वयिन्यस्तामत्वाद् किमपि न निपीडामभजत स पुनरधिदुष्टोऽस्य जनको गुरुप्या तद्गेहे किल वरुणपाशैस्तमरुणद् गुरुच्छासान्नित्ये स पुनरनुगान्धैत्यतनयान् परममपि विज्ञानमशिषत् पिता शृण्वन् बाल प्रखरमखिलम् त्वदिपरम् वृषान्तप्राहीनम् कुलहृदयकस्ते बलमिति बलम् मे वैकुण्डः तव जगताम् चापि सबलम् स एव त्रैलोक्यम् सकलमिति धीरोऽयमगती अरे क्वासौ क्वासौ सकल जगदात्मा हरि प्रबिन्दे स्म स्तम्बम् करवालो दिदि सुधः अधः पश्चादिष्णो न हि विदि वदितुमीशोऽस्मि सकसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडयमा नारायणाखिल गुरो भगवन् नमस्ते हरे कृष्णा गुरुवायुरप्पा नारायणा नारायणा नारायणा